सुदुघा हि घृतश्च्युतः। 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 ऋषिभिः सम्भृतो रसः। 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 सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। सुदुघा हि घृतश्च्युतः। ऋषिभिः सम्भृतो रसः। ब्राह्मणेष्वमृतगुंहितम्। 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 येन देवाः पवित्रेण। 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 ब्राह्मणेष्वमृतगुंहितम्। ब्राह्मणेष्वमृतगुंहितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुंहितम्। ब्राह्मणेष्वमृतगुंहितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुंहितम्। ब्राह्मणेष्वमृतगुंहितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। सुदुघा हि घृतश्च्युतः। ऋषिभिः संहृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। सुदुघा हि घृतश्च्युतः। ऋषिभिः संहृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। सुदुघा हि घृतश्च्युतः। ऋषिभिः संहृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। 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 तेन सहस्रधारेण। तेन सहस्रधारेण। तेन सहस्रधारेण। तेन सहस्रधारेण। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन। सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। आत्मानं पुनते सदा। तेन सहस्रधारेण। तेन सहस्रधारेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। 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 प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् सुदुघा हि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् सुदुघा हि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् सुदुघा हि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम्। हिरण्यवर्णा शुचयः पावकाया सुजातः कश्यपो यास्मिन्द्रः। अग्नय्या गर्भं दधिरे विरूपास्तान आपश्यज्ञस्यो न भवन्तु। या सागुं राजा वरुणो याति मध्ये सत्यान्वृते अवपश्यञ्जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यज्ञस्यो न भवन्तु। यासां देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्धन्ति शुक्रा स्तान आपश्यज्ञस्यो न भवन्तु। शिवेन मा चक्षुषा पश्यदा पश्शिवया तनुवोपस्पृशतत्त्वचं मे। सर्वागुम् अग्निगुं रप्सुषदो हुवेवो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः। पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत। पवित्रेण पुनाहि मा। शुक्रेण देवदीप्यत। अग्ने क्रत्वा क्रतुगुम्रनो। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्मतेन मुनीमहे। उभाभ्यां देव सवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति दिव्यागात। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सरमाज्येषु। वयज्ञस्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनादो। वातः प्राणेने शिरोमयो भूः। द्यावा पृथिवी पयसा पयोभिः। ऋतावरी यज्ञिये मा पुनीता। बृहद्भिः सवितस्त्रिभिः। वर्षिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहिमा। येन देवा अपुनत। येनापो दिव्यङ्कषः। तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरध्येति। ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिष्वना। पावमानीर्यो अध्येति। ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पे मधूदकम्। पावमानी स्वस्त्ययनीः। सुदुघा हि पयस्वदेः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। पावमानीर्दिशन्तु नः। इमं लोकमथो अमुम्। कामान् समर्थयन्तु नः। देवीर्देवैः समाभृताः। पावमानी स्वस्त्ययनीः। सुदुघा हि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम्। ॐ हिरण्यवर्णासु चयः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नया गर्भं दधिरे विरूपास्तान आपश्यज्ञस्य न भवन्तो। या सागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानान्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यज्ञस्य न भवन्तो। यासां देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यज्ञस्य न भवन्तो। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवो पस्पृशतत्त्वचं मे। सर्वागुम् अग्निगुं रप्सुषतो हुवे भो वैवर्चो बलमोजो निदत्त। पवमानः सुवर्जनः। पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवता। पवित्रेण पुनाहिमा। शुक्रेण देवदीद्यत। अग्ने क्रत्वा क्रतुगुम्रनो। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्म तेन पुनीमहे। उभाभ्यां देव सवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सधमाद्येषु। वयग्स्याम पदयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। पातः प्राणेने शिरो वयोभूः। ध्यावा पृथिवी पयसा पयोभिः। श्रितापरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रिभिः। वर्षिष्ठैर्देवमन्मभिः। अग्नै दक्षैः पुनाहिमा। येन देवा अपुनत। येनापो दिव्यङ्कषः। तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानिरद्येति। ऋषिभिः संहृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिश्वना। पावमानीर्यो अद्येति। ऋषिभिः संहृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधूदकम्। पावमानी स्वस्त्ययनीः। सुदुघाहि पयस्वतीः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। पावमाने दिशन्तु नः। इमं लोकमथो अमुम्। कामान् समर्थयन्तु नः। देवीर्देवैः समामृताः। पावमानी स्वस्त्ययनीः। सुदुघाहि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। राजापत्यं पवित्रम्। हिरण्यवर्णा सुजयः पावकाया सुजातः कश्यपो यास्विन्द्रः। अग्नेया गर्भन्दधिरे विरूपास्तान आपश्यज्ञस्य न भवन्तु। या सागुं राजा वरुणो याति मध्ये सत्यामृते अपपश्यञ्जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यज्ञस्य न भवन्तु। यासां देवादिविकृण्वन्ति भक्ष्यया अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं दयसोन्दन्ति शुक्रास्तान आपश्यज्ञस्य न भवन्तु। शिवेन मा चक्षुषा पश्यता पश्शिवया तनुवोपस्पृशत्वचं मे। सर्वागुम् अग्निगुं रप्सुशतो हुवे भोमहि वर्चो बलमोजो निधत्त। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देव जनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवद। पवित्रेण पुनाहि मा। शुक्रेण देवरीत्यद। अग्ने क्रत्वा क्रतुगुम्रनो। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्मदेन पुनीमहे। उभाभ्यां देव सवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनरी देव्यागाद। यस्यै बह्वीस्तनुवो वीतवृक्षाः। तया मदन्तः सदमाज्येषु। वयज्ञस्यामपतयोरहीणाम्। वैश्वानरो रश्मिभिर्मा पुनादो। वादः प्राणेने शिरो वयो भूः। या वा पृथिवी पयसा पयोभिः। ऋतावरी यज्ञिये मा पुनीता। बृहद्भिः सवितस्त्रिभिः। वर्षिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनदा येनापो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानिरज्येति। ऋषिभिः संवृतगुम्रसम् सर्वगुं सभूतमश्नादि स्वदितम् मातरिश्वना पावमानिर्यो अद्येति। ऋषिभिः संवृतगुम्रसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पे मधोदकम् पावमानी स्वस्त्ययनीः सुदुघाहि पयस्ववेः। ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः। ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण आवमान्यः पुनन्दु मा राजापत्यं पवित्रम्।